बद्ध पद्मासनस्तं वीतं बासो वसानं नवकाँ वामांखारुडसीथा मुककमलमिडलोच्चनं निराधापं। नानालांखारतीतं तततं उर्चटामंडलं रामचंद्रं। चरितं प्रवुनादस्या सतकोटी प्रमिस्थारं। एकैकमक्षरं एक उमस महापातकनाशनम् द्यापनीलोत्फलश्यामं रामं राजीवलोचनं जानकीलक्ष्मणोपेतं जटामुकुटमण्डितं सीतोणधनुर्भावं नक्तं चारान्तकं स्वलीलाय जगत्रात्रो माविर्भुतमजं रामरक्षाम् पटेत् पटेभ्राग्न दशरदात्मजः कौसल्यो यो दृशो पातु विश्वामित्रप्रियः श्रुति घ्राणं पातु मकत्राता मुखं सौवृद्धवत्सलः जिह्वां विद्यानिधि पातु कण्ठं स्कन्दो दिव्यायुधा पातु भूजो वग्नेशकार्मुक करो सीतापति पातु हृदयं जमद्दघ्नाचित् मध्यं पातु करद्वं सीनाभिं जम्बावद्राशयः सुग्रीवेशापटि पातु सत्यद्देहनुमद्भ्रभु ऊरुरगुत्तमा पातु रक्षकुला जानुनी सेतुकृतात्पु जङ्गे दशमुखान्थरः पादो विभीषणस्रीता पातु रामो किलं वपुः एतां रामबलोपेतं रक्षां व्यासु कृतिं पटे सा चिरायुस्सुखिपुत्री विजयीवन हि भवेत् पातालभूतलाव्योपचारिणश्चर्मचारिणः नाद्रष्टुमपि ना साकस्थे रक्षितं रामनः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पाप्रर्मुक्तिं मुक्तिं च विन्दति जगच्चैत्रैकमन्त्रेण रामन्नामाभिरक्षितं या कण्ठे दारे तस्या करस्तसर्वसिद्धया वज्रपुञ्जरानमेतं यो रामकवचं स्मरेत् आव्याहताज्ञा सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने रामरक्षामिमां हर तदा लिखितवान् राबुद्धो बुधकोशिका आरामकल्पवृक्षाणां विरामसकलात्पदम् अभिरामस्त्रिलोकानां रामश्रीमन्सन प्रभु करुणोरूपसम्पन्नो सुकुमारो महाबलो पुण्डरीकविशालाशु चिरकृष्णाजिनाम्बरो फलमूलासिनो तापसो ब्रह्मचारिणो पुत्रो दशरथदुःसैन्यो भ्रातरो रामलक्ष्मणो शरण्यो सर्वसत्त्वानां श्रेष्ठो सर्वतन्मुषताम् रक्षकुलनिहन्तारु त्रयेतां नो रघुत्तमः आत्तासजतनुषा विकसृषा पक्षया सुगनिशं गसङ्घिनो रक्षणाय मम रामलक्ष्मणं भग्रतः पदि सदैव गच्छतां सन्नद्धकवचीकड्गी चापबानधरो युवा गच्छन्नोदरा नश रामपातु सलक्ष्मणः रामो दाशरथि सूरो लक्ष्मणौ चारोवली काक्सुस्व पुरुषपूर्णा कौसल्यो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तम जानकी वल्लभ श्रीमान् प्रमेयपराक्रमः इत्येतानि जमे नित्यं मद्भक्तश्रद्धयान्वितः अश्वमेदादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दुर्वातदश्यामं पद्माक्षुप्तवाशं स्तुवन्ति नाम भित्तिव्यर्नते संसारिणो नरः रामं लक्ष्मणपूर्वाजं रघुवरं सीतापतिं सुन्दरं काकुत्सं करुणार्णवं गुणनिधं विभ्रप्रियं धार्मिकं राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलतिलकं राघवं रावणारिं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नादाय सीताय पतिहे नमः श्रीराम राम रघुनन्दन राम श्रीराम राम भरताग्रज राम राम श्रीराम रामरणकर्कस राम राम श्रीराम राम शरणं भव राम राम माता रामो मत्भिमचन्द्रः स्वामी रामो मत्स्कः रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालु नान्यं जाने न ना जाने न जाने दक्षिणे लक्ष्मणो लक्ष्मणूयास्य वामे च जनकात्मजा पुरतो मारुतीर्यस्य तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं राजीवने रूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मातुल्यवेगं जितेन्द्रियं बुद्धिमातं वरिष्ठं पातात्मजं वानरयुधं मख्यं श्रीरामदूतं शरणं प्रपद्ये कूजान्तं मधुरं रामेति मधुरं मधुराक्षरुण्यकविताशाकं वाल्मीकि वाल्मीकिकोकिलम् आपादमपहा जनं भव सुखसम्पदं तज्जनं यमदूतानं राम रामेति गर्जनं रामो राजा मणि सदा विजयते रामो रमेशं भजे रामे न बेहत निसा रामाय तस्मै नमः रामं नस्परायणं परतरं रामस्य दासोऽस्मि मे चित्तलय सदा भव मनोरमे सहस्रनाम तत्तुल्यं रामनाम वरानने इति श्रीमुदकौशिकमुनिविरचितं श्रीराम रक्षस्तोत्रम् जय श्रीराम